दशरथकृतं शनिस्तोत्रं प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन सरितः सागरा यावत् यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमीक्षाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च। अधोदृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः। त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वरदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित्। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन सरितः सागरा यावत् यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमीक्षाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च। अधोदृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वरदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित्। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरा यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमीक्षाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च। अधोदृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वरदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित्। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरा यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमीक्षाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च। अधोदृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वरदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित्। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरा यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमीक्षाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च। अधोदृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वरदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित्। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरा यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमीक्षाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च। अधोदृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः। त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वरदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित्। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरा यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमीक्षाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च। अधोदृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः। त्वया विलोकिताः सर्वे। नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वरदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित्। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरा यावत् यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमीक्षाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैवं तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीत्तुष्टो वरं वरमसुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च। अधोदृष्टेः नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्यांश्च सिद्धविद्याधरोरगाः। त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे सौरे वरदो भव भास्करे। एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः। प्रसन्नो यदि मे सौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कस्यचित्। इति श्रीदशरथकृतं शनिस्तोत्रं सम्पूर्णम्।